श्री अश्विनी अश्विनीदेवतास्तोत्रं प्रपूर्वगौ पूर्वजौ चित्रभानुगिरा वाशंसामि तपसाह्यनन्तौ दिव्यौ सुपर्णौ विरजौ विमानौ अधिक्षिपन्तौ भुवनानि विश्वा हिरण्मयौ शकुनीसां परायौ नासत्यदस्रौ सुनसौ वैजयन्तौ शुक्रं वयन्तौ तरसा सुवेम्ना वधि व्ययन्तावसितं विवस्वतः ग्रस्तां सुपर्णस्य बलेन वर्तिकाम् अमुञ्चतामस्विनौ सौभगाय तावत्सुवृत् तौ नमन्त मायया वसत्तमा गा अरुणावुदावहन शस्तिस्च गा वस्त्रिष्ठ अस्चदे नवहा येकम् नाना गोष्ठा विहता येकदोहना तावस्वी नवदोहतो धर्म मुक्तिम एकाम्नाभिं सप्तशत अराश्रिताः प्रधिष्वन्या विंशतिरर्पिता अराः अनेमि चक्रं परिवर्तते जरं मायास्विनौ समनक्तिचर्षणी एकं चक्रं वर्तते द्वादशारम् षण्णाभियेकाक्षमृतस्य धारम् अस्मिन् देवा अधि विशक्ताः विषक्ताः तावश्विनौ मुञ्चतो मा विशीदतम् अश्विनाविन्दुमममृतं वृत्तभूयो तिरोधत्तामश्विनौ दासपत्नी हित्वा गिरिमश्विनौगामुदाचरन्तौ तद्वृष्टिमह्ना प्रस्थितौ बलस्य युवां दिशो जनयथो दशाग्रे समानं मूर्ध्निरथयानं वियन्ति तासां यातं देवा मनुष्याः क्षितिमाचरन्ति युवां वर्णान् विकुरुथो विश्वरूपान् ते धिक्षिपन्ते भुवनानि विश्वा ते भा देवा मनुष्याः क्षितिमाचरन्ति तौना न सत्यावस्विना वामहे वाम स्रजं च यां विभृतः पुष्करस्य तौ न सत्यावमृता वृता वृथा वृते देवास्तत्प्रपदे न सूते मुखेन गर्भं लभतां युवानौ गतासुरे तत्प्रपदे तत प्रपदेन सूते सद्यो जातो मातरमत्ति गर्भह तावस्विनो मुंचथो जीवसेगा स्तोतुं न शक्नोमि गुणैर्भवंतौ चक्षर्विहीनः पति संप्रमोहः दुर्गे हमस्मिन् पतितोस्मिकूपे युवां शरण्यौ शरणं प्रपद्ये इति श्री महाभारते आदि पर्वणि तृतीयोध्याये अश्विन स्तोत्रम्